हरे कृष्णा माता जी। हरे कृष्णा। हरे कृष्णा माता जी। हरे कृष्णा प्रभु। हरे कृष्णा स्वाति माता जी। हरे कृष्ण माता जी। Hare Krishna. We'll start with the prayers. Om Ajnana Timirandasya Jnananjana Shalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobishtam Stapitam Yena Bhutale Swayam Rupaya Kada Mahyam Dadanti Swapadantikam Namao Vishnupadaya Krishna Preshtaya Bhutale Srimate Bhakti Vedanta Swami Niti Namine Namaste Saraswati Devi Gauravani Pracharine Nirvisesha Shunyavadi Paschata Deshatarine Jaya Sri Krishna Chaitanya प्रभु नित्यानंदा श्री अद्वैता गदाधार श्रीवासादि गौर भक्त वृंदा हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम रामा हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 रामा राम रामा हरे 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 हराय नमः कृष्ण यादवाय नमः यादवाय माधवाय केशवाय नमः हरिहराय नमः कृष्ण यादवाय नमः यादवाय माधवाय गोविन्दाय नमः श्री कृष्ण हरि बोल गोपाल हरि बोल राधा रमण गोविंद हरि बोल श्री कृष्ण हरि बोल गोपाल हरि बोल राधा रमण गोविंद हरि बोल जय राधा गोविंद राधे जय गौरनिताय गौरनिताय जय गौरनिताय जय पंचतत्व जय पंचतत्व पंचतत्वा जय पंचतत्वा जय प्रभुपादा प्रभुपादा जय प्रभुपादा निताय गौर हरि बोल हरि बोल
Hari Bol, Nitai Gaur Hari Bol. So welcome you all. Hare Krishna. Wish you all happy Ekadashi. अथ प्रथमोऽध्यायः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे सामवेतायुयुत्सवः मामका पाण्डवाश्चैव किम अकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यामुपसङ्गम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्या महतीं चमुं व्यूढं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथा दृष्टकेतु चेकिताना काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवा युद्धमन्युश्च विक्रान्ता उत्तमौजश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एवा महारथा अस्माकं तु विशिष्टाये तानि बोधा द्विजोत्तमा नायका मम सैन्यस्य संयार्तं तान् ब्रवीमि ते भवान् भीष्मस्य कर्णश्च कृपश्च समितिं जया अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्ते त्यक्तजीविता नानाशास्त्रप्रहरणा सर्वे युद्धा विशारदा अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं त्व इदं ये तेषं बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागम् अवस्थिता भीष्मम् एवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जयनं हर्षन् करवृद्धा पितामहा सिंहनादं विनोदश्चै शङ्खं दद्मौ प्रतापवान् तथा शङ्खश्च भैर्यश्च पानवानक गोमुखा साहसैव अभ्य हन्यन्ता सा शब्दस्तुमुलोऽभवत् तथा श्वेतैर्हयैर्युक्ते महती शान्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरा अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरा नकुला सह देवश्च सुघोषौ मणिपुष्पकौ कश्यश्च परमेश्वासा शिखण्डी च महारथा दृष्टद्युम्नो विराटश्च सत्यकिश्च अपराजिता द्रुपदो द्रौपदेयश्च सर्वेषा पृथ्वीपते सौभद्रश्च महाबाहु शङ्खं दद्मौ पृथक् पृथक् सघोषो धातराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो अभ्यानुनादयन् अता व्यवस्थितान् दृष्ट्वा धातराष्ट्रन् कपिध्वजा प्रवृत्ते शास्त्रसम्पाते धनुरुज्जम्य पाण्डवा ऋषिकेशं तदा वाक्यम् इदम् आह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मे अच्युता यावत् एतान् निरीक्षेऽहं योद्धुकामान् अवस्थितान् कैर्माया सह योद्धव्यम् अस्मिन् रणासमुद्यमे योत्स्यमानान् अवेक्षेऽहं या एते अत्र समागतः धातराष्ट्रस्य दुर्बुद्धे युद्धे प्रिया चिकित्सवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडकेशेन भारता सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षितम् उवाच पार्थ पश्यैतान् सामवेतान् कुरूनिति तत्र पश्य स्थितान् पार्था पितॄन् अथा पितामहान् आचार्यान् मातुलान् भ्रात्रान् पुत्रान् पौत्रान् सखींस्तथा स्वासुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्षस्य कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया पर्याविष्टो विषिदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सिद्धन्ति मम गात्राणि मुखं च परिशुष्यति वेपस्तु च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात् त्वक्षैव परिदह्यते न च शक्नोमि अवस्थातुं भ्रमतीवा च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वं स्वाजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगे जीवितेन वा येषम् अर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च तायुमेव शिता युद्धे प्रणाम त्यक्त्या धनानि च
आचार्या पितरा पुत्रस्तथैव च पितामहा मातुला श्वशुरा पौत्रा शाला सम्बन्धनस्तथा एतान्न हन्तुमिच्छामि ज्ञातोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किं नु मही कृते निहत्या दातराष्ट्रान् का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतान् अततायिना तस्मान् नरहा वयं हन्तुं दातराष्ट्रान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्याप्येतेन पश्यन्ति लोभोपहत चेतसा कुलक्षया कृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापद् अस्मानिवर्तितुं कुलक्षया कृतं दोषं प्रापास्याद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मे नाश्ते कुलं कृष्णम् अधर्मोऽपि भवत्युता अधर्माभिभवत् कृष्णा प्रदुष्यन्ति कुलस्त्रिया श्रीसुदुष्टा सुवर्ष्णेया जायते वर्णसङ्करा सङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो ह्येसं लुप्तपिण्डोदक क्रिया दोषैरेतैर्कुलज्ञानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वतः उत्सन्ना कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति अनुशुश्रुमा अहो वाता महत्पापं कर्तुं व्यावासिता वयं यद्राज्या सुखलोभेन हन्तुं स्वाजनमुद्यता यदि माम प्रतीकारम् अशास्त्रं शास्त्रपानया तातराष्ट्रश्रणे हन्योस्तन्मे क्षीमतरं भवेत् संजय उवाच एवमुक्तार्जुनः संख्ये रतोपस्था उपाविशत् विसिजा सासरं चापम् शोकं संविघ्नमानसा श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः हरे कृष्णा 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 हरे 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 राम हरे राम राम हरे राम हरे हरे। हरे कृष्ण माताजी। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ द्वितीयोऽध्यायः। संजय उवाच तन्तता कृपयाविष्टम् अश्रुपूर्णा कुलेक्षणं विषिदन्तमिदं वाक्यम् उवाच मधुसूदन। श्री भगवान् उवाच कुतस्त्वा कश्मलमदं विषमे समुपस्थितम् अनार्यजुष्टमस्सर्ग्यम् अकीर्तिकरमर्जुनम् क्लेव्यं मास्मं गमः पार्थ नैतत्त्वयुपपद्यते श्रुद्रं हृदय दौर्बल्यं त्यक्तो तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणे च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामास्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चेत्त्वद्विघ्न कतरन्नो गरीयो यद्वा जयेम यादिवानो जयेयुः यानेव हत्वा न जिजीविषामस्ते स्थिताः प्रमुखे धार्तराष्ट्रा कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसमूढचेताः यच्छ्रेयस्यानिश्चितं ब्रूहि तन्मे श्रियस्तेऽहं शादिमान् त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्योषणमन्द्रियाणाम् अवाप्य भूमावसपन्नमुद्रं रुद्रं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्ता ऋषिकेशं गुडाकेशं परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णी बहूवः तमुवाच ऋषिकेश प्रसन्नीव भारत तेन रोयुभयोर्मध्ये विषिदन्तमिदं वचः
श्रीभगवानुवाच अशोच्यान्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून गताश्चु सूंश्च नानुशोचन्ति पंडिताः न त्वेवाहे जातु नासन् न त्वेन नेमे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारे यौवनं जरा तथा देहांतर धीरस्त्र न मोहयति मात्रा स्पर्शास्तु कौन्तेय शीतीक्ष्णो शीतोष्ण सुख दुःखदाः आगमापायिनो नित्यास्तांस्तितिक्ष स्वभारत यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोमृत्य त्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरुपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यसोक्ताश्च नोक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्दुद्धस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते प्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशं नित्यै य एनमजमव्ययम् कथं स पुरुषः पार्थ कङ्घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गुणाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहितपावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेदो शोष्य एव च नित्यः सर्वगतस्थाणुरचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेहं वदित्वेन नानुशोचति मर्हसि अत चैन्यन्निता जातं नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवैर्जन्म मृतस्य च तस्मादपि हार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्य तत्पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्य आश्चर्यवच्चैन्यमन्यः शृणोति श्रुत्वाप्येन वेदन चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्व भारत तस्मात् सर्वाणि भूतानि तत्त्वं शोचितुमर्हसि स्वधर्ममपि चाक्ष्य न विकम्पितुमर्हसि धर्मादि यद्धाश्रेयो यन्यत् सति यस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अत चैत्त्वमिमं धर्मं संग्रामं न करिष्यसि न ततः सर्वधर्म कीर्ति च हित्वा पाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभावितस्य च कीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मन्स्यन्ते त्वां महारथाः तेषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् विद्यस्यन्ति तवाहिताः
निन्दत्तस्त्वं सामर्थ्यं ततो दुःखतरं किम् हतो वा प्राप्स्यसि स्वर्गे जित्वा वा मोक्ष्यसे भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाययो जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखाह्यनन्ताश्च बुद्धयो व्ययसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्यभिपिश्रितः वेदवादरतः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदाम् क्रियाविशेष बहुलां भोगेश्वर्य गतिं प्रति भोगेश्वर्य प्रसक्तानां तया बहुत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यस्तस्थो निर्योगक्षेम आत्मवान् यावानार्थ उद्गपाने सर्वतः सम्प्लुतोदके सावान् सर्वेषु वेदेषु ब्राह्मणस्य अभिजानता कर्मण्यवाधिकारस्ते मा फलेषु कदाचन मा हेतुर्भू माते संगोस्त्व कर्मणि योगस्तः कुरु कर्माणि संगं त्यक्ता धनञ्जय सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगास्द धनञ्जय बुद्धौ शरणमविच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभो सुकृत दुष्कृते तस्माद्दो ज्ञायुज्यस्व योगं कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्ता मनीषिणः जन्मबन्ध विनिर्मुक्ता पदं गच्छन्त्यनामहम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यते तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्व च श्रुतिप्रतिपन्ना ते यदा स्थायस्ति निश्चला समाधावचला बुद्धिस्तदा योगवमाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधि स्थस्य केशव स्थितधिः किं प्रभाषेत किमासीत व्रजेत किम् श्री भगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुदिग्रमणः सुखेषु विगतस्पृहः वीतरागभयक्रोधस्थितिर्धीर्मनुरिच्यते यः सर्वत्रानिभिस्नेहः तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य यज्ञा प्रज्ञा प्रतिष्ठिता यदा संहृते चायं कूर्मो ज्ञानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीन हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्ते शूपधापजायते संगात् संजायते काम कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमम् स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेस्तु विषयानिन्द्रियैश्चरन्
आत्मवश्यैर्विविधेयात्मा प्रसाद मधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिर्शान्तस्य कुतः सुखम् इन्द्रियाणां हि चरते यन्मनोनुविधीयते तदस्य हरिति प्रज्ञा वायुर्ना वामि वाम्भसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्य जागृति संयमी तस्य जागृतिभूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचल प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् यद्वत् कामायं प्रविशन्त सर्वे न शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमाश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा भ्राम्य स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थितवास्यान्मन्तकालेऽपि ब्रह्म निर्वाणं मृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्य योगो नाम द्वितीयोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। अथ तृतीयोऽध्यायः। अर्जुन उवाच ध्यायसि चेत कर्मस्ते मता बुद्धिर्जनार्दन तं किं कर्माणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहायासि ममे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवान् उवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन संख्यानं कर्मयोगेन योगिनां न कर्माणमरम् आरम्भान् नैष्कर्म्यां पुरुषोष्णुते न च संन्यासनदेवा सिद्धिं समाधि गच्छति न हि कश्चित् क्षणमापि जातु तिष्ठति कर्मकृत् कार्यते हि अवसा कर्म सर्वासा प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसि स्मरान् इन्द्रियार्थान् विमूढात्मा मिथ्याचरन् स उच्यते यस्त्व इन्द्रियाणि मनसा नियम्य रपते अर्जुन कर्मेन्द्रियैः कर्मयोगम् आसक्ता सा विशिष्यते नियतं कुरु कर्म त्वं कर्म जायो हि अकर्मणा शरीरा यत्रापि चाते न प्रसिद्धयेत कर्मणा यज्ञात् कर्मणो अन्यत्र लोकोऽयं कर्मबन्धना तदर्थं कर्म कौन्तेय मुक्तसङ्गा समाचर सह यज्ञ प्रजा दृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रविश्यध्वम् एषावोस्त्व इष्टकामधुक् देवान् भवयता नेना ता देवा भवयन्तु वा परस्परं भवयन्त श्रेया परम् अवाप्स्यत इष्टान् भोगं हि वो देवा दास्यन्ते यज्ञभाविता ते दत्ता अप्रदायैभ्यो यो भुङ्क्येस्तेन एव सा यज्ञशिष्टास्ति न सन्तो मुच्यन्ते सर्वकिल्बिषये भुञ्जते ते त्वा अगं पापा ये पचन्ति आत्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्नसम्भवा यज्ञात् भवति पर्जन्यो यज्ञकर्मा समुद्भवा कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरा समुद्भवं तस्मात् सर्वागतं ब्रह्म नित्यं यज्ञ प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हत्या आगायोर् इन्द्रियारामो मोघं पाता स जिह्वति
यस्त्वात्मा रतिर्येव स्यादात्मतृप्तश्च मानव आत्मन्येव च सन्तुष्टा तस्या कार्यं न विद्यते नैव तस्या कृतेनर्थो न कृतेनेह कश्चनः न कस्य सर्वभूतेषु कश्चित् अर्थाव्यपाश्रयः तस्मादासक्तः सततां कार्यं कर्म समाचर असक्तो हि अचरं कर्म परम् आप्नोति पुरुषः कर्मण्येव हि संसिद्धिम् आशिता जनकादया लोकसङ्ग्रहमेवापि सम्पश्यान् कर्तुमर्हसि यद्यद् आचरति श्रेष्ठः तत्तत् एव तरो जनः स प्रयात् प्रमाणं कुरुते लोकस्तत् अनुवर्तते न मे पर्तास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तम् अवाप्तव्यं वर्त एवाच कर्मणि यदि हि अहं न वर्तेयं जातु कर्माणि अतीन्द्रिया मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सिद्य तुरिमे लोका न कुर्यं कर्म चेदहं शङ्करस्य च कर्तास्या उपहन्यम् इमा प्रजः सक्ता कर्माणि अविद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जानायेत् अज्ञानं कर्मसङ्गिनां जोषये सर्वकर्माणि विद्वान् युक्ता समाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहङ्कारा विमूढात्मा कर्ताहम् इति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणगुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्ण विदो मन्दान् कृष्ण विन्ना विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युज्यस्व विगताज्वरा ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो नाशुयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वे एतद् अभ्यसूयन्तो नानुतिष्ठन्ति मे मताम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसाम् सदृशं चेस्ततेष्वस्य प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यसि इन्द्रियस्येन्द्रियर्थाते रागद्वेषौ व्यवस्थितौ तयोर्नावसमागच्छेत् तौ हि अस्य परिपन्थिनौ श्रेयान् स्वधर्मविगुणः परधर्मा स्वनुष्ठिता स्वधर्मे निधनं श्रेया परधर्मो भयावहः अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पुरुषः अछिन्नमपि वर्ष्णेया बलद् इव नियोजितः श्रीभगवानुवाच काम एषः क्रोध एषः रजो गुणः समुद्भवान् महासनो महापाप्मा विद्धि एनमिह वैरिणम् धूमेनाव्रियते वह्नि यतो दर्शो मलेन च यतो लब्धेन आवृतो गर्भास्तथा तेनेदम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्य वैरिणा कामरूपेण कौन्तेय दुष्पुरेण नलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमो हयात्येष ज्ञानानाम् आवृतदेहिनां तस्मात् त्वम् इन्द्रियाणि अदौ नियम्य भरतर्षभ पाप्मानं प्रजाह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धेर्यो बुद्धे परतस्तु स एवं बुद्धे परं बुद्ध्वा संस्थाप्य आत्मानमात्मना जाहि शत्रुं महाबाहो कामरूपं दुराशतम् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः हरे कृष्णा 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 हरे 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 राम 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 हरे कृष्णा. Yes, Rohini Mataji, you can read chapter 4.
यस माताजी, हरे कृष्ण। अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगप्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवामात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामिति सो अर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भाव आगताः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्यः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किम् अकर्मेति कव्योऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो हि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येद् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तकृत्स्न कर्मकृत् यस्य सर्वसमारम्भ कामसङ्कल्पवर्जिताः ज्ञानग्निदग्धकर्माणं ताम् अहु पण्डितं बुधाः त्यक्त्वा कर्मफलसङ्गं नित्यतृप्तो निराश्रयः कर्मण्य अभिप्रवृतोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यदृच्छालभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः यज्ञाचरत कर्म समाग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवम् एवापरे यज्ञं योगिनः पर्युपासते ब्रह्मग्नौ अपरे यज्ञं यज्ञैवोपजुह्वति श्रोत्रादीन् इन्द्रियाण्यन्ये समयज्ञाशु जुह्वति
शब्दादीन् विषयान् अन्य इन्द्रियाग्निषु जुह्वति सर्वा इन्द्रियाकर्माणि प्राणकर्माणि चापरे आत्मसंयम्य योगानौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्तथा परे स्वाध्यायाज्ञानयज्ञश्च यतः संशितव्रताः आपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणः अपरे नियता आहार प्राणान् प्राणेषु जुह्वति सर्वेप्य एते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मा ज्ञानविद्धितान् सर्वान् एवं ज्ञात्वा विमुक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञ ज्ञानयज्ञ परन्तप सर्वं कर्माखिलं पार्था ज्ञाने समाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषाणि द्राक्षस्यात्मनि अथो मयि द्राक्षस्य आत्मन्य अथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तारिष्यसि यथैधांसि समिद्धो अग्निर्भस्मसात् कुरुते अर्जुन ज्ञानग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्ध कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति यज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्माद् अज्ञानसम्भूतं हृतस्थं ज्ञानसि आत्मनः चित्वैनां संशयं योगम् अतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम अथ चतुर्थोऽध्यायः श्रीकृष्णार्पणमस्तु हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा हरे राम हरे कृष्णा। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण माता जी, प्रणाम। हरे कृष्ण। हरे कृष्ण माताजी। ओम श्री कृष्ण परमात्मने नमः। अथ पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छ्रेययो एतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवान् उवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथक् फालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। यत् साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते।
नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्नन् अस्नन् गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रविमांभसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तज्ज्ञानं येषां नासितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानं तन्निष्ठा परायणाः गच्छन्तः पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनिचैव स्वपाके च पण्डिताः समदर्शनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैता यदात्मानः सर्वभूतहिते रताः कामक्रोधविमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यां चक्षुर्सैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतीन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तारमेज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं रुच्यते ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः हरे कृष्णा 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 हरे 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 राम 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 हरे हरे अथ षष्ठोऽध्यायः ध्यानयोगः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यः सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्नस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव समः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानम् आत्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मानस्तु शत्रुत्वे वर्तेत् आत्मैव शत्रुवतो जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः
ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनः सुहृन्मित्रार्युतासीनां मध्यस्तद्वेषबन्धुषु द्वेष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निरासीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्यां स्थिरमासनमात्मनः नात्युत्थितं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्यात् योगमात्मविशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रसन्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्नतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुनाम् युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधश्च योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग योगसंहितम् न स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्सैवेन्द्रियग्रामं विनियम्यं समन्ततः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चलति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवत् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंशयतात्मना योगो दुष्प्राप इति मे मतिः पश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगात् चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रविमनश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वदन्यः सम्यक् यस्यास्य चेता न युपपद्यते
श्रीभगवानुवाच पार्थनैवेह न मुद्रा विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतान् लोकान् उषित्वा सरस्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमतां ये तत्ति दुर्लभतरं लोके जन्म यदीदृशं यत् तत्र तं बुद्धिसंयोगं लभते पौर्हदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवसोऽपि सः जिज्ञासुरपि योगस्य ब्रह्म शब्दब्रह्माति वर्तते प्रयत्नात्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेन अन्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ध्यानयोगो नाम षष्ठोऽध्यायः। हरे कृष्णा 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 हरे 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 राम हरे राम राम हरे हरे हरे। हरे कृष्ण माताजी। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः। श्री भगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानन्देहं सविज्ञानम् इदं वक्ष्याम्य शेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातमव्यमविष्यते। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिनां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमतिस्त्वान्यां प्रकृतिं विद्धि मे परां जीवभूताय महाबाहो ययेदन्धार्यते जगत् एतद्योनिनि भूतानि सर्वाणीत्यपधारय। अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परत्तरज्ञानत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शमखे पौरुषं नृषु पुण्यो गन्धपृथिव्याय च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलविताञ्चाहं कामरागविवर्जितम् धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तन्विद्धि न त्वं तेषु ते मयि। त्रिभिर्गुणमयैर्भावे एभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम्। दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मामेतान् ते। न मां दुष्कृतिना मूढाः प्रपद्यन्ते नराधमाः मायया प्रहतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषा ज्ञानी नित्ययुक्त एक भक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारा सर्व एवैते ज्ञानित्वात्मेव मे मतम्
आस्थितः स हि युक्तात्मा मामे वाप्नोत्तमं तमां गतिम् बहुनय जन्मनामन्ति ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञाना प्रपद्यन्ते देवताः तन्तन्नियमामास्थाय प्रकृत्या नीता स्वया यो यो यान्तनुमभक्त श्रद्धयर्चितुमिच्छति तस्य तस्माचलां श्रद्धां तामेव विदधाम्यहम् सत्तया श्रद्धया युक्ता तस्याराधनीमीहते लभते च ततः कामान् मय्येव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवजयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यते मामुबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चर्चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वन्द्व मोहेन भारत सर्वभूतानि सम्मोहन सर्गे यान्ति परन्तप तेषां त्वन्तगतं पापै जनानां पुण्यकर्मणां ते द्वन्द्वमोहिनी मुक्ता मोहिनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विद कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञै च ये विदुः प्रयाणकालेऽपि च मान् ते विदुर्युक्तचेतसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण हरे माता जी। कृष्णा माताजी। Yes, yes, yes. कृष्णा माताजी, shall I begin? अथ अष्टमोऽध्यायः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसंज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नात्यत्र संशयः। यं यं वापि स्मरन् भावं त्यजन्त्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यार्पितमनो बुद्धिः मामेवैष्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारं मनोरणीयामनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये
सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्धन्याध्यात्मनः प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिः परमां गताः आब्रह्म भुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं ते होरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवत्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात् तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरिह शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे Mataji has a very beautiful voice, Harshali Mataji. Hare Krishna. थैंक यू माता जी Anvita Mataji is not there, no, I think. Anvita Mataji. Yes, come on. हरे कृष्ण माता जी माता जी can you hear me? माता जी can you hear me? Yes, Mataji, we can hear you. Anvita Mataji, we can hear you. माता जी श्री भगवान उवाच इदं ते ज्ञातं प्रवक्ष्यामि अनुसूयवे ज्ञानं विज्ञानप्सितं यज्जत्वा मोक्षं सुवत् राजविद्या राजप्रियं पवित्रम् इदम् उत्तमम् प्राप्यस्वगमं धन्यं सुसुखं कर्तुमव्ययम् अशत्राणां धर्मस्य परं तपः अपर्याप्य मां वर्तन्ते संसारवर्धमाने मया ततम् इदं सर्वं जगदव्यक्तमूर्तेन मत्स्थानि सर्वभूतानि न चाहं केशव अवस्थितः न च मत्स्थानि भूतानि पश्य मे योगम् ऐश्वर्यम्
भूतवेन च भूतस्थो मामत्मा भूतभवानः यतो कशो स्थितो नित्यं वायुः सर्वत्र गुरुमहन् तथा सर्वाणि भूतानि मत्स्थानीति उपाध्यायः सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामेकं कल्पक्षये पुनस्तानि कल्पदौ स्थाजम्यहम् प्रकृतिं स्वम् अवस्थाभ्य विश्राजमि पुनः पुनः भूतग्रमम् इमं कृष्टम् अवश्यं प्रकृतेर्वसत् नाचमं तानि कर्माणि निबध्नन्ति जय उदासीनवदासीनं सक्तं तिष कर्मसु मयोदक्षेण प्रकृति सचराचरम् कीर्तनादेन कौन्तेय जगत् परिवर्तते अवजनन्ति मां तन्माश्रितम् परं भवमजं तन्माश्रितम् मोगशंग कर्माणि मोगज्ञानं राक्षसमशरणं च भवति महात्मानस्तु मां पार्थदैवं प्रकृतिराश्रितः भजन्ते ज्ञानं बुद्धिः मार्गेयम् सततं कृत्यन्तं मन्दितं पश्चादयोर्थ नामस्यान्तु श्यामं भक्त नित्ययुक्तं भासते ज्ञानेन्द्रियं चाप्येन निजां तोहं उपासते एकत्वेन प्रकृतेन विष्णुतोमुखम् अहं क्रतुरहं स्वदहं मन्त्रोऽहं विद्याम्यहम् अज्ञरहं पिताहम् अस्य जगतो मया दत्ता पितामहः वेदं पवित्रम् ओङ्कारः ऋक्समयजुर् एव च गतिर्वार्ता प्रभुः साक्षी वश श्रवणं श्रुतु प्रभवः प्रलयस्थानं विधानं बीजमव्ययम् तापाम्यहम् अहं वर्षं न गणं युत्सर्जमि च अमृतं च वा मृत्युश्च सदसच्चहम् अर्जुन त्रैविद्यमां समपहपूतपाप यज्ञैरिस्त्व स्वतं प्रतियन्ति ते पुण्यमसन्देह असुरेन्द्रलोकं नश्नान्ति दिव्यं भोगम् ते तं भुक्त्वा सर्वलोकं विशालं किञ्चे पुण्यमार्तलोकं विशान्ति एवं त्रयधर्मम् अनुप्रपन्ना गता गता कामकमलवते अनन्येन चिन्तयन्तो मां ये ज्ञानपर्युपासते तेषां नियुक्तानां योगक्षरं वाहमेऽहम् ये अपि अन्यदेवता भक्त्या ये जानते श्रद्धयान्वित ते अपि मामेव कौन्तेय जानति अविधिपूर्वकम् अहं हि सर्वयज्ञानां भुक्तश्च प्रभुरेव च न तु माम् अभिजनन्ति तत्त्वेन च वन्दिते यते देवान् मृतदेवान् मृतान्यते पिताव्रतः भूतानि यते भूततेज यदि यन्ति मां यज्ञोऽपि मम पात्रं पुष्पं बहलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या उपहारार्थम् अस्नामि प्रयतत्मनः यत् करोषि यदाश्नासि यज्जुहोषि ददासि यत् यत् तपस्यासि कौन्तेय तत् कुरुष्व मदार्पणम् शुभाशुभ पहलेरेव मोक्षे कर्मबान्धिने संन्यस्य योगयुक्तात्मा विमुक्तो मामुपश्यसि समोऽहं सर्वभूतेषु न मे द्वेषस्ति न प्रियः ये भजन्ते तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेतः दुराचारो वदति मम अनन्यभक् सदुरेव च मान्यत सम्यग् अभिष्टोभिः सह शिक्षुर्भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय व्रतजन्मनि नामे भक्तः प्रणश्यति मामे पाठ विपश्यत ये अभिसूय पापयोनः तेतो विश्वस्तथा सुदृष्टे अपि यति परं गतिम् किं पुनर्भ्रमण पुण्य भक्तराजस्य स्तुतः अनित्यमसुखं लोकमिमं प्रपय वदस्व मां मन्मना भवमद्भक्तो मद्यजि मां नमस्कुरु मामेव शेषे द्वैवम् आत्मानमत्रयानः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यानां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे राजा विद्या राजा हरे कृष्ण हरे कृष्ण हरे कृष्ण। अथ दशमोऽध्यायः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवं न महर्षयः अहम् आदिर्हि देवानां
महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः मध्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एवे पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोका इमः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ति मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा असीतो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्धृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवाः स्वयमेवात्मनात्मानं वेत्थ त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वां व्याप्य तिष्ठसि कथं विद्यामहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहम् आत्मा गुडाकेश सर्वभूताशयस्थितः अहम् आदिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मनुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पवकश्चास्मि मेरुः शिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम् सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवः समश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमाश्चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शत्रभृतां भृतामहं झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी आदिरन्तश्च मध्यं चैवाहमर्जुन
अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् अद्भुत अहम् उद्भवश्च भविष्यताम् कीर्तिश्रीवाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽस्मि ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामः अप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान्मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तद् एष तद् एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजांशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टम् विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यानां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्ण। हरे कृष्ण माताजी। अथ एकादशोऽध्यायः विश्वरूपसन्दर्शनयोगः। श्रीकृष्णपरमात्मने नमः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्तयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष महाप्यामपि चाव्ययम् एवमेतत्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तत्शक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवान् उवाच पश्य मे पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। संजय उवाच अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकथा अपश्यत्तेव देवस्य शरीरे पाण्डवस्तथा ततः सविस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा स्फुटविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपं
नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलोकाद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुतासवक्त्रं स्वतेजसा विश्वमितं तपन्तं द्या वा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्गा विसन्ति केचित् भीता प्राञ्जलयो गृह्णन्ति स्वस्ति इत्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च सात्या विश्वेस्मिनो मरुतश्चोष्मपाश्चां गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्टा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि समं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहस्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाना विसन्ति दंष्ट्राकरालानि भयानकानि केचित् विलग्नादसनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नासाय समृद्धवेगाः तथैव नासाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसेघ्रसमानः समन्ता लोकान् समग्रान् वदनैज्वलब्धिः तेजो विरापूर्य जगत् समग्रं भासस्तवोग्राः प्रपतन्ति विष्णु अक्याहि मेघो भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता पृथ्यनिकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष राज्यं समृद्धम् मयैवैते निहिता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योथ वीरान् मया हतांस्त्वं जहिमा व्यतिष्ठ युध्यस्वजेतापि रणे सपत्नान् सञ्जय उवाच एवत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सदद्गदं भीतः प्रणम्य अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्येष्यतरनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यञ्चितसिद्धसङ्गाः कस्माच्च तेन मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवी स जगन्निवासा त्वमक्षरं सदसत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निदानं वेत्तासि वेद्यं च परं च धाम त्वया ततं
विश्वमनन्तरूपा वायोर्यमि वायो वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् ततः पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्या अमितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासातमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोदवाप्यच्युत तत्समक्षं तक्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् त्वत्समोऽस्तव्यनिकः कुतोऽन्यो लोकत्रये अप्यप्रतिमप्रभावाम् तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीश मेजं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देव रूपं प्रसीद देवेश जगन्निवासा किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनेन दानेन च तपोभिरुग्रैः एवं रूपः शक्य अहं त्रिलोके द्रष्टुं त्वदन्येन कुरु प्रवीरः मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमेदं व्यपेतभिपीडितमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्याम् सञ्जय उवाच इत्यर्जुनं वासुदेवस्त्वदुक्ता स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्यवपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तं सौम्यं जनार्दन तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवान् उवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देव अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया सख्या अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यस्य मामेति पाण्डव ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे एकादशो विश्वरूप संदर्शन योगो नाम एकादशोऽध्यायः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे जय कृष्ण माता जी, धन्यवाद। हरे कृष्ण माता जी। अर्जुन अथ द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः श्रीभगवानुवाच मया वेश्मनो ये मम नित्ययुक्ता उपासते श्रद्धया परयोपेतस्ते मे युक्ततमाः मताः ये तु अक्षरम् अनिर्द्वेषम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थम् अचलं ध्रुवं संयम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ये प्राप्नुवन्ति मामेव सर्वभूताहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्ता सत्यचेतसाम् अव्यक्ता हि गतिर्दुःखं देववाग्भिरवाप्यते
ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्तं नित्यसंसारसागरात् भवामि न चिरापार्धं मया वेशित चेतसाम् मया एव मनद्वस्त्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशय तथा चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन तततो मां प्राप्तुं धनञ्जय अभ्यास्याभ्यासमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि पूर्वं सिद्धिम् अवाप्स्यसि तथैतदपि असक्तोऽसि कर्तुं मद्योगम् आश्रितः सर्वकर्मफलत्यागं ततः कुर्यात्मावान् श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानं ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागश्चानन्तरम् अद्वेष्टा सर्वभूतानां मैत्रकरण एव च निर्ममो निरहङ्कारः समदुःखसुखं शमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर् मद्भक्तः मे प्रियः यस्मान्मोजते लोको लोकान्मोजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो स च मे प्रियः अनिपेक्षः उदासीनो गतव्यत सर्वारम्भपरित्यागी मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समसत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसंगविवर्जितः तुल्यनिन्दास्ति स्तुतिर्मानि सन्तुष्टो येन केनचित् स्थिरामतिर्भक्तिमान् मे प्रियो नरः यत् धर्मात्मवेदं यथोक्तं पर्युपासते श्रद्धया न मत्परमा भक्तास्तेऽतीव मे प्रियः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण
हरे कृष्णा। हरे कृष्णा। हरे कृष्णा। अथ हरे त्रयोदशोऽध्यायः। प्रकृतम् अर्जुन उवाच प्रकृतं पुरुषं चैव क्षेत्रं क्षेत्रं यमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते एतद् यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति रेव च। श्रीभगवान् श्रीभगवानुवाच इदं क्षेत्रज्ञां चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रज्ञो क्षेत्रज्ञयो ज्ञानं यच्च ज्ञानं मतं मम तन्क्षेत्रं यच्च यदृच्छा यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तां समासेन मे शृणुः। ऋषिर्बुधय गीता बहुधा गीतां छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रवदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतानि अहङ्कारो बुद्धिरव्ययमेव च इन्द्रियाणि दशैकं च पञ्चेन्द्रिया गोचरा इच्छा द्वेषा सुखं दुःखं सङ्गस्तश्चेतना धृति एतत्क्षेत्रं समासेन साविकारम् उदाहृतम् अमानित्वं मदम्बित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्माविनिग्रह इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्यु जरा व्याधि दोषानुदर्शनम् आसक्तिर् अनभिस्वङ्गा पुत्रादारागृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपातिषु मयि चानन्ययोगेन भक्तिरव्याभिचारिणी विविक्तादेशसेवित्वम् रतिर्जान संसदि अध्यात्मज्ञानने नित्यत्वं तत्त्वा अजनाथन दर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यत् अतो अन्यतः ज्ञानं यत् वक्ष्यामि यज्ञात्वामृता अश्नुते अनादिमत्परं ब्रह्म नासत्तान्नासदुच्यते सर्वतः पानिपदं तत् सर्वत्रोक्षिरोमुखं सर्वथा श्रुतिमालोके सर्वम् आवृत तिष्ठति सर्वेन्द्रियाय गुणाभ्यासम् सर्वेन्द्रिया विवर्जितम् असक्तं सर्वपृच्छैव निर्गुणं गुणभोक्त च बहिरात्मश्च भूतानाम् आचार्यं चरमेव च सूक्ष्मत्वात् तात अविज्ञेयं धीरस्थं चान्तिके च तत् अविभक्त च भूतेषु विभक्तम् इव च स्थितम् भूता भात्र च तज्ञेयं कृष्णेषु प्रभविष्णु च ज्योतिषम् अपि तैज्योतिस्तामसा परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्ता एत विनयः मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्धि विकारंश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्याकरणकर्तृत्वे हेतुर्प्रकृति उच्यते पुरुषा सुखदुःखानां भोक्ते हेतुरुच्यते। पुरुषा प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् करणं गुणसङ्घस्य सद् असद्योनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वर परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः
य एवं वेति पुरुषं प्रकृतिं च गुणैः सह सर्वत्र वर्तमानोऽपि न स भूयो अभिजायते। ध्यानेनात्मानि पश्यन्ति केचिद् आत्मनः अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्व एवम् अजानन्ता श्रुतान्वेभ्य उपासते तेऽपि चातीतरन्त्येव परायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञ संयोगा तद्विद्धि भरतर्षभ। स्मरन् सर्वेषु भूतेषु तिष्ठं परमेश्वरं विनिश्यत्वा अविनाशत्वं या पश्यति स पश्यति समं पश्यति सर्वत्र समाविष्टम् ईश्वरं नहि नास्ति आत्मनात्मानं यतो याति परं गतिं प्रकृतेयैव च कर्माणि क्रियमाणानि सर्वशः या पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूता पृथग्भावम् एकस्थमनुपश्यति तत एवाच विस्तारं ब्रह्म सम्पद्यते ततः अनादित्वं निर्गुणत्वात्। परमात्म्यम् अव्यय शरीरस्थपि कौन्तेय न करोति न लिप्यते यथा सर्वागतं संस्याद् आकाशं नोपलिप्यते सर्वत्र वशितो देहे तदात्मानोपलिप्यते यथा सर्वागतं संस्याद् अक्षयं नोपलिप्यते सर्वत्र वशितो देहे तदात्मानोपलिप्यते यथा प्रकाशयति एकः कृष्णं लोकम् इमां रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तारं ज्ञानचक्षुषा भूता प्रकृतिमोक्षं च ये विदुर्यान्ति ते पराम्। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण रचयिता माताजी, यस यू कैन। हरे कृष्ण हरे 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 कृष्ण माता जी। हरे कृष्ण। अथ चतुर्दशोऽध्याय श्रीभगवानुवाच परं भूया प्रवक्ष्यामि ज्ञानानं जनमुत्तमं यज्ज्ञानाद्वा मुना सर्वे परं सिद्धिमितो गता इदं ज्ञानमुपाश्रित्य मम सर्धं धैर्यम् अगता सर्गे अपि नोपजायन्ते प्रलयेन वितन्ति च मम योनि महद्ब्रह्मा तस्मिन् गर्भं ददाम्यहं सम्भवा सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्ताय सम्भवति यः तासां ब्रह्मा महद्योनि अहं बीजाकृता पिता तत्त्वं राजसमा इति गुणा प्रकृतिसम्भवा निबध्नाति महाबाहो देहि देहं अव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तामस्त्व अज्ञानाजं विद्धि मोहनं सर्वदेहिनम् प्रमादलस्य निद्राभिः तन्निबध्नाति भारत। सत्त्वं सुखे संजयाति राजस्कर्माणि भारत ज्ञानमवृत्य तु तामः प्रमाणे संजयति उत राजस्तमः च विभूय सत्त्वं भवति भारत राजसत्त्वं तमश्चैव तमसत्त्वं रजस्ततः सर्वद्वारेषु देहेऽस्मिन् प्रकाश
उपजायते ज्ञानं यदा तदा विद्यात् विविधं सत्त्वमिति उत लोभः प्रवृत्ति आरम्भा कर्माणमसमस्वय राजसि एतानि जायन्ते विविधे भारतार्षभा प्रकाशप्रवृत्तिश्च प्रमादो मोह एव च तामासि एतानि जायन्ते विविधे कुरु नन्दन यदा सत्त्वे प्रवृद्धिस्तु प्रालायं यदि देहभृत् तदोत्माविदं लोकान् अमलं प्रतिपद्यते राजसि प्रालयं गत्वा कर्मसङ्गीषु जायते तदा प्रलीनतामासि मूढयोनिषु जायते कर्मणा सुकृतस्याहुः सात्विकं निर्मलं फलम् राजसु परं दुःखम् अज्ञानं तमसा फलम् सत्त्वत् सञ्जायते ज्ञानं राजसो लोभ एव च प्रमादः मोहो तामासो भवतो अज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजस जगन्या गुणवृत्तिस्था अधो गच्छन्ति तामस नान्यं गुणेभ्यः कर्तारम् यदा द्रष्टानुपश्यति गुणेभ्यः च परं वेति मद्भावं सोऽधिगच्छति गुणान् एतनदत्यात्रीन् देहि देहसमुद्भवन् जन्म मृत्युजरा दुःखे विमुक्तो अमृतमश्नुते अर्जुनवाच कैलिङ्गे त्रीन् गुणान् एतन् अतीतो भवति प्रभु किमचर कथं चैतां त्रिन्गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तान्ति काङ्क्षति उदासीनवदसीनो गुणैयो न विचालये गुणवर्तन्त इति एवं यो अवस्थितादि निङ्गते समदुःखा सुखा स्वस्था समालोकलोतस्मात् कञ्चन तुल्यप्रिया प्रियो धीरा तुल्यनिन्दात्मसंस्तुति मानापमानयोस्तुल्या तुल्यो मित्रारिपक्षयोः सर्वरम्भापरित्यागी गुणातीता स उच्यते मम च यो अव्यभिचारेण भक्तियोगेन सेवते सा गुणसमतीत्यातन् ब्रह्मभूयाय कल्पते ब्राह्मणो हि प्रतिष्ठानम् अमृतस्य विस्य च शाश्वतस्य च धर्मस्य सुखाश्चैकन्तिकस्य च इति श्रीमहाभारते शतसहस्रं संहितायां व्ययशिक्षायां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयो विभागयोगो नाम चतुर्दशोऽध्यायः हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्ण माता जी। हरे कृष्ण माताजी। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमदाशाकम् अश्वत्थं प्रभुरव्ययम् छन्दंसि यस्य पर्णानि यस्तं वेद स वेदवेत् तदाश्चोर्ध्वं प्रस्यस्तस्य शाखा गुणप्रवृत्तिः विषयप्रबलाः तदस्य मूल्याननुशान्तानि कर्माणि बन्धीनि लोके न रूपमस्य तथा बलव्यते नान्तो न चार्दि न च सम्प्रष्टितः अश्वत्थं नैनं सुवृद्धं योजनं शास्त्रेण दृढेन चित्वा तथा पादं तथा परिगतव्यं यस्मां रतन निबध्यन्ते भूय तमेव चाद्यं पुरुषं प्रपद्ये यथा पवित्र प्रस्तस्परात् निर्माणमजितसङ्गदोष्य अद्यात्मत्वं वन्दे सुखदुःखसंवेद गच्छन्ति विद्यापदम् अव्ययम् न तद्पश्यति सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम
मम विंशो जीवलोके जीवभूतः सनातनः मनः शास्त्रेन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चापि उत्कर्णेश्वरः इति वैतानि संयति बाह्यर्गन्धनि वाश्रय श्रोत्रं चक्षुस्पर्शनं च रसनं दहनमेव च अधिष्ठाय मानश्च यमशयं सेवते उत्क्रामन्तं सितं वापि भोजनं मग्नं विमुद्रणं पश्यन्ति जनचक्षुः ये योगिनश्चैनं पश्यन्ति आत्मानि अवस्थिताम् एतान्ते उत्कर्माणो नैनं पश्यन्ति अक्षितसः यदादित्यगतं तेजो जगत् पश्यते यत्विदं यच्चन्द्रं यच्चग्नौ तत्तेजो विधिमानकम् त्वमविश्य च भूतानि ददन्यमे अहम् अद्य स उष्णं च सदिः सर्वसमुद्भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्रपन्नः संयुक्तः पश्यामि अनं चतुर्विधं सर्वत्र सर्वस्य चाहं हृदि सन्निविष्टो मतांश्कदर्पणमपोहनं च वेदश्च सर्वैरहमेव वेदो वेदान्तकृद्वेदविधेयो चाहम् देवायमे पुरुषलोके अक्षर एव च अक्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्तवन्यः प्रायतत्मनोद्धृतः यो लोकं त्रयमविश्य बिभर्ति अव्यय ईश्वरः यस्माक्षरो अततोऽहमक्षरदपि चोत्तमः अतोऽस्मि लोके वेदे च प्रवृत्तिः पुरुषोत्तमः योऽहम् एवमसम्मूढो जनार्दन पुरुषोत्तमः स सर्वविधि भजति मां सर्वसवेन भारतः इति गयतं शास्त्रमिदम् उत्तमं वाङ्गः एतद्भूतो बुद्धिमान् चेत् कृतस्य भारत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः हरे कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण हरे कृष्ण माता जी। अथ षदशोऽध्याय श्रीभगवानुवाच अभयं सत्त्वसंशुद्धि ज्ञानायोगाविवस्थिता दानं दामश्च यज्ञश्च स्वाध्यायस्तपैजवम् अहिंसा सत्यमाक्रोधः त्यागः शान्त्यपैस्तुनं दया भूतेषु अलोलुप्त्वं मर्दवं हर्यच अचापलम् तेज क्षमा धृता शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं देवीम् अभिजातस्य भारत दम्भो दर्प अभिमानश्च क्रोधापायुक्षयमेव च अज्ञानं च वितस्य पादसम्पादमशुरिम् देवी सम्पाद विमोक्षाय निबन्धनाति मासु च सम्पदां देवीम् अभिजातोऽसि पाण्डव द्वौ भूतः सर्गलोकेऽस्मिन् दैव असुर एव च दैवो विस्तारसा प्रोक्ता असुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च ज्ञानानाविदो असुरा न शौचं न विचारारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगद् आहु अनीश्वरम् अपस्फरसम्भूतं किं मन्ये कामहेतुकम् एतं दृष्टमवाप्त अवाप्तभ्या नाशात्मानो अल्पबुद्धय प्रभवन्ति उग्रकर्माणः जगतो अहिता काममश्रित्य दुष्पूरं दम्भमानमदन्विता मोहगृहीत्वसद्ग्रहन् प्रवर्तन्ते असुचिव्रता चिन्तम् अपरिमेयं च प्रलायन्तमपाश्रिता कामो प्रभोगा परमा एतावत् इति निश्चिता नाशपाशशान्तिबाधा कामक्रोधपरायण ईहन्ते कामभोगार्थम् अन्याय्येनादसञ्चयन् इदमद्य मया लब्ध्वम् इमं प्रपश्ये मनोरथम् इदम् अस्तीदमपि मे भविष्यादि पुनर्दानम् अशो माया हता
अनिशे चापरन् आपि ईश्वरो अहमहं भोगी सिद्धो अहं बलवान् सुखी अध्यो अभिजानवन् अस्मि को अन्यो अस्ति सदृशो माया यक्षे दस्यामि मोदिशा इति अज्ञानविमोहिता अनेकचित्तविभ्रान्त मोहजालसमावृता प्रकर्षताकामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितस्तब्धा ध्यानमानमदन्विता यज्ञाते नाम यज्ञिस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिता मम आत्मा परदेहेषु प्रद्विषन्तो अभयसु सूयकतन् दृष्टकुर्वन् समरेषु नराधमन् क्षिपामि अजस्रम् अशुभन् असुरिव एव योनिषु असुरिव योनिम् आपान मूढजन्मानि जन्मनि मम अपायापयैव कौन्तेय ततो यन्ति अधमं गतिं त्रिविधं नरकेषेधं द्वारं नाशानम् आत्मनः कामक्रोधस्तथा लोभा तस्मात् एतत्त्रयं त्यजेत् एते विमुक्ता कौन्तेया तमो द्वैस्तुभिः अचरति आत्मनः श्रेष्ठया ततो यन्ति परं गतिम् यः शास्त्रविदमुत्तिष्ठत्या वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परं गतिं तस्मात् शास्त्रं परमं ते परमान्नं ते कार्यकार्यव्यवस्थितो ज्ञानाद्वशास्त्रविधानोक्तं कर्म कर्तुमिहर्हसि इति श्रीमहाभारते शतसाहस्र्यां संहितायां व्ययशिक्षायां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवसुरसम्पद्विभागयोगो नाम चतुर्थोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे हरे कृष्ण कृष्ण माता माता जी। हरे कृष्ण। ओम श्री परमात्मने नमः। अथ सप्तादशोऽध्यायः श्रद्धात्रय विभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य युजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः। श्रीभगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यत् श्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्यं सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहाराः सात्विकप्रियाः कट्वं लवणमात्युष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टामपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यामेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थामपि चैव यत् युज्यते भरतश्रेष्ठा तं यज्ञं विद्धि राजसं विधिहीनामसृष्टान्नं मन्त्रहीनामदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यामहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मा विनिग्रहः
भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तत हि प्रोक्तं राजसञ्चलमध्रुवं। मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं। दातव्यामिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम्। अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमव असत्कृतमव असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सदिति निर्देशो ब्राह्मणस्त्रिविधः स्मृतः। ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा। तस्मादोमित्युदाहृत यज्ञदानातपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां। तदित्यानभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते। प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते। कर्म चैव तदर्थीयं सदित्येवाभिधीयते। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्यनो इह। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तादशोऽध्यायः। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। ॐ श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च हृषीकेश पृथुकेषु निषूदन। श्रीभगवान् उवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यम् इति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानातपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिष्टं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्या न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानां तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्ताराम् आत्मानां केवलं तु यः पश्यत्य कृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि सा इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म सङ्ग्रहः ज्ञानं कर्म च कर्ता च हृदैव गुणभेदतः रोचते गुणसङ्ख्याने यदा वच्छृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु यत्तज्ज्ञानां विद्धि सात्विकं पृथक्त्वेन तु यज्ञानां नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानां विद्धि राजसम्
यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासां तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत् तामसमुच्यते मुक्तसङ्गो न संवादी धृत्युत्साहसमन्वितः सिद्ध्योर्निर्विराकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं वृत्तेश्चैव गुणदस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी हृद्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या वृत्तिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् वृत्त्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्धमते यत्र दुःखान्तां च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामसमुदाहृतम् एतदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियावीशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिराजवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मस्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्मस्वभावजं कृषिगौरक्षवाणिज्यं वैश्यकर्मस्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यदा विन्दति तत् शृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वान्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानां नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषोऽव्युदस्य च विविक्तसेवी लघ्वासी यतवाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्म भूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञाता विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्वपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे विद्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत
तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यातरं मया विमृश्यैतदशेषेण यदेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः पविता न च मे तस्मात् अन्यः प्रियतरो भुवि अद्वेष्य ते च इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टः स्यामिति मे मतिः श्रद्धावानसूयश्च शृणुयादापि यो नरः सा कच्चिदज्ञानसमूहः प्रशस्ते धनञ्जय अर्जुन उवाच वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममाश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतगुह्यामहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादम् इममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि चामुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजान् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीद्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः हरे कृष्ण कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण कृष्ण हरे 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 कृष्ण हरे हरे राम हरे हरे राम राम हरे राम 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 हरे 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 कृष्ण हरे माताजी कृष्ण हरे हरे कृष्ण कृष्णा थैंक यू सो मच माता जी हरे हरे वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः हरे कृष्णा